नमः सर्वेभ्यः। अद्य कोविदवर्गस्य एकत्रिंशः पाठः, आगस्ट् मासस्य नवमः दिनाङ्कः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मिनमो गुरवे। न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। गतैः पञ्चदशभिः वर्गैः अस्माभिः समासानां सामान्यपरिचयः प्राप्तः। अनेकस्य पदस्य एकपदीभवनं समासः इत्युच्यते। समासः चतुर्विधः भवति, अव्ययीभावः, तत्पुरुषः, द्वन्द्वः, द्विगुः इति। तत्र अव्ययीभावसमासे समस्तपदम् अव्ययं भवति, पूर्वपदम् अपि सामान्यतः अव्ययं भवति। तत्र प्रमुखेषु केषुचित् अर्थेषु अव्ययीभावसमासानाम् उदाहरणानि ज्ञातानि। ततः तत्पुरुषसमासः, तत्र बहवः प्रभेदाः सन्ति। सामान्यतत्पुरुषः सप्तधा भवति, द्वितीया, तृतीया, चतुर्थी इत्यादि। कर्मधारयः, यत्र तत्पुरुषसमासे समानाधिकरण्यं भवति पूर्वोत्तरपदयोः, सः कर्मधारयः इत्युच्यते। तत्रापि बहवः प्रभेदाः सन्ति, विशेषणपूर्वपदकर्मधारयः, उपमानपूर्वपदकर्मधारयः इत्यादि। द्विगुसमासः द्विविधः समाहारः, एक एव वस्तुतः त्रिविधः, किन्तु अत्र एक एव प्रभेदः अधीतः, समाहारद्विगुः। नञ् प्रभृतयः पञ्चसमासाः सन्ति, नञ् समासः, कु समासः, गतिसमासः, प्रादिसमासः, उपपदसमासः इति। तेषां सर्वेषां सामान्यनियमाः, उदाहरणानि अस्माभिः ज्ञातानि। बहुव्रीहिसमासः अन्यपदार्थप्रधानः, तत्र सामान्यतः सः समानाधिकरणबहुव्रीहिः भवति, कदाचिद्व्यधिकरणः। नञ् पूर्वपद, सः पूर्वपद, उपमानपूर्वपद इत्यादि प्रभेदाः अपि दृष्टाः। द्वन्द्वसमासः समुच्चयः पदार्थयोः मेलनं, द्वन्द्वः इत्युच्यते। तत्र इतरेतरः समाहारः इति द्वेधा द्वन्द्वसमासः भवति। इत्येवं सर्वे समासाः अधीताः। अत्र अस्माकं वर्गे रमा भगिनी इति काचित् पठति, तया समासप्रकरणस्य संक्षेप कृतः। सो शी हेस् कलेक्टेड् सेलेक्ट् स्लैड्स् फ्रम् अवर् प्रेसेण्टेशन्स् अर्लियर् सो दट् देर् इस् इट् इस् अ सम्मरी आफ् द एण्टैर् समासप्रकरणं। सो समासः नाम कः, तत्र प्रमुखानि पारिभाषिकपदानि, समासस्य प्रभेदाः, ततः तत्पुरुषसमासस्य प्रभेदाः, तत्र सामान्यतत्पुरुषस्य उदाहरणानि, एकैकस्यापि समासस्य नियमः, उदाहरणानि, एवं प्रथमा तत्पुरुषः, द्वितीया तत्पुरुषः इत्येवं सर्वेषामपि समासानाम् उदाहरणानि, नियमाः, एतेषां सङ्कलनं। सो दिस् इस् जस्ट् अ सेलेक्षन् आफ् वाट् वी हेव् बीन् डूयिङ्ग्, सो विच् विल् प्रोबब्लि बि वेरि यूस् फार् ए क्विक् रीकेप् और् यु नो वेन् यु आर् स्टडिङ्ग् फार् द एक्साम्स् फार् रिविजन्। अतः अस्य सर्वेषामपि समासानां, सो तिल् अव्ययीभाव, सो एव्रिथिङ्ग् इस् हियर्, वी विल् अप्लोड् दिस् डाक्युमेण्ट् वित् दिस् क्लास् मेटीरियल्, सो यु केन् यूस् इट्, यु केन् इदर् टेक् अ प्रिण्ट् औट् और् यु केन् यूस् इट् फार् अ रिविजन् आफ् द समासप्रकरणम्। सो गृहकार्यमासीत्, तत्र प्रथमं समस्तपदस्य वस्तुतः विग्रहवाक्यं लेखनीयं। सो मोस्ट् आफ् दीस् आर् मल्टिपल् समासस्, दीर्घसमासाः सन्ति, तेषां विग्रहवाक्यं लेखनीयम् इति प्रथमं गृहकार्यमासीत्। ये वक्तुम् इच्छन्ति हस्तम् उन्नयन्तु। सो ततः पूर्वम् एकम् अहं प्रदर्शयामि, वाट् इस् द वे आर् प्रोबेब्लि बै फालोयिङ्ग् अ प्रोसेस् इट् मे बि ईजियर् टु ब्रेक्
लाङ्ग् समासस् गतवर्गे अपि उक्तं पुनः अस्मिन् वर्गे वदामि आरम्भिकस्तरे सो अस्य क्रमस्य आश्रयणेन दीर्घसमासानां विग्रहवाक्यकथनं सुलभं स्यात् इति सो प्रथमं सर्वदा भवति टु ऐडेण्टिफै द काम्पोनेण्ट्स् कानि अवयवानि सन्ति हौ मेनि काम्पोनेण्ट्स् आर् देर् सो त्री भुवन गुरुः इति त्रीणि पदानि सन्ति त्रीणि पदानि सन्ति चेत् समासद्वयं वक्तव्यम् So there are two ways in this, right? One is you take 2 by 2 and go ahead, what we call like a forward pass. So you first see which two and then combine that with two. That is one way. The other is a backward way where we just try to split this into two parts, which makes sense. Say three bhuvana guru. Three ityasya, three ityarthaha. Bhuvana is the words. गुरु द प्रिसेप्टर् कः अर्थः आङ्ग्लभाषया वा अस्माकं भाषया वा चिन्तयामः चेत् गुरुः द प्रिसेप्टर् आफ् त्री वर्ल्ड्स् इत्यस्ति अतः वि विल् ब्रेक् दोस् टू पार्ट्स् गुरुः कस्य गुरुः त्रिभुवनस्य गुरुः अतः आदौ तं समासं कुर्मः त्रिभुवनस्य गुरुः त्रिभुवनगुरुः तत्र षष्ठी तत्पुरुषसमासः त्रिभुवनस्य गुरुः त्रिभुवनगुरुः इदानीं पुनः त्रिभुवनस्य इत्यत्र भागद्वयम् अस्ति अतः त्रिभुवनं वाट् इस् त्रिभुवनं द समाहार द ग्रूप् आफ् त्री वर्ल्ड्स् इस् काल्ड् त्रिभुवन समाहार द्विगुसमासः जानीमः त्रयाणां भुवनानां समाहारः त्रिभुवनम् इति समाहारद्विगुसमासः सो लेखनसमये उभयथापि लेखनं शुद्धं यु केन् फस्ट् डू त्रयाणां भुवनानां समाहारः त्रिभुवनम् अण्ड् देन् त्रिभुवनस्य गुरुः त्रिभुवनगुरुः तदपि शुद्धमेव देर् इस् नो नथिङ्ग् राङ्ग् इन् रैटिङ्ग् इट् ईदर् वे विच् एवर् यु फील् इस् ईजियर् You feel is better or, you know, you understand better, you can follow either of those ways. Okay? So, samanyataha anena kramena lekhanam sulabham syat iti. Okay. So, atra tribhuvananam guruhu iti bhavativa iti samaharadviguhu asmabhihi adhitam yada samaharaha kriyate tada ekavachanantam eva bhavati. The group is always ekavachananta. सो पञ्चानाम् अङ्गानां समाहारः पञ्चाङ्गं त्रयाणां भुवनानां समाहारः त्रिभुवनम् इत्यत्र सर्वत्र एकवचनान्तम् एव भवति समाहारद्विगुसमासे अग्रे गच्छामः अधीतबहुशास्त्रः इति वाक्यं चन्द्रशेखरन् महोदय न श्रूयते नमस्ते श्रूयते वदतु अधीत बहु शास्त्र इति किञ्चित् उच्चैः बहु मन्दमस्ति अधीत बहु शास्त्र इति पदत्रयं बहु अस्तु अधीतः बहुशास्त्रम् अधीतं येन सह इति अन्ते अधीत बहुशास्त्राणि बहुशास्त्राणि अधीतानि येन सह बहुशास्त्रम् इत्यस्मिन् बहूनि बहु सामान्यतया बहूनि शास्त्राणि एव बहूनि शास्त्राणि कः समासः कर्मधारयः कर्मधारयः सम्यक् सो अधीतानि बहुशास्त्राणि येन सह सो अधीतबहुशास्त्रः इत्यस्य कः अर्थः ही हू हेज़् स्टडीड् मेनि शास्त्रास् ओके सो मेनि शास्त्रास् बहुशास्त्राणि अधीतानि हेव् बीन् स्टडीड् बै हूम् सो अधीतानि
बहुशास्त्राणि येन सह अधीत बहुशास्त्रः. दट् इस् द मीनिङ्ग् आफ् द होल् वन्. अत्र पुनः तत्व समानाधिकरण बहुव्रीहि समासः. बहुशास्त्राणि इत्यत्र पुनः समासः अस्ति. बहूनि शास्त्राणि बहुशास्त्राणि. बहूनि इति शास्त्रस्य विशेषणं, विशेषण पूर्वपदकर्मधारयः. सो बहूनि शास्त्राणि बहुशास्त्राणि. अधीतानि बहुशास्त्राणि येन सह अधीत बहुशास्त्रः. कर्मधारयः ततः बहुव्रीहि समासः. अग्रिमम्, अपहृत प्रियपत्नी कः? जयश्री भगिनी. नमस्ते भगिनी. अपहृत प्रियपत्नी कः? प्रियापत्नी यस्य सः प्रियपत्नी कः? बहुव्रीहि. अपहृता प्रियपत्नी यस्य सः अपहृत प्रियपत्नी कः? बहुव्रीहि. ओके, द्वितीयं शुद्धम्, अपहृता प्रियपत्नी यस्य सः. बट् प्रथमं, इफ् यु डू प्रियपत्नीक फस्ट्, यु हेव् टु जायिन् दट् प्रियपत्नीक. ओके, वेट्. सो लेट्स् गो रिवर्स्, सो दट् विल् बि ईजि. अपहृत प्रियपत्नीकः, त्रीणि पदानि सन्ति. सो वन् समास विच् यु सेड् वास् पर्फेक्ट्. अपहृता प्रियपत्नी यस्य सः. ही हूस् बिलवेड् वैफ् हेस् बीन् stolen or kidnapped. So apahrata priyapatni kaha. Atra punaha priyapatni iti samasaha. Natu priyapatni kaha iti. Right? Ambagini. So priyapatni ityasya kaha samasaha? Priyapatni? Priyapatni, priyapatni. Samyak. Tatra karma dharayaha. So if you do first, only if you do priyapatni yasya, then you cannot relate apahrita, because you have already reached Rama. Say, assuming we are talking about Rama. So if we say priya patni yasya saha kaha ramaha, but then Rama was not apahrita, so you cannot further relate it with apahrita, right? Ambagini. Avagatam kila. I'm just trying to, I mean, it's a very common this one. So apahrata priyapatni yasya saha is the first step, which is perfect. Samanadhikarana bahuvrihihi. Tatra priyapatni tu priyapatni priyapatni iti karmadharayaha. Priyacha sa patni cha ityapi bhavativa am. Karmadharaya samase sarvatra dvedha vigraha vakyam vaktum shakyate. Itukte visheshana purvapada karmadharaye. So priyapatni priyapatni, priyacha sa patni cha priyapatni, ubhayam api sadhu, doshah nasti. Agrimam padam mahalakshmi. Chatvarah padani atah tri samasah. मुख्यमन्त्री, मुख्यः मन्त्री, कर्मधारेः, कार्यालयः, कार्यस्य आलयः, षष्ठीतत्पुरुषः, मुख्यमन्त्री कार्यालयः, मुख्यमन्त्रिणः कार्यालयः षष्ठीतत्पुरुषः. सम्यक्, उत्तमम्. सो मुख्य मन्त्री कार्य आलय इति चत्वारि पदानि सन्ति. So what is it? Basically, office of the chief minister. So mukhyamantrinaha karyalayaha. Tatra shashti tatpurusha samasaha. Idanim bhagadvaye api samasaha asti. Mukhyamantrinaha ityapi samasaha. Karyalayaha ityapi samasaha. Tarhi mukhyamantrinaha ityatra katham. Mukhyaha mantri, mukhyamantri. तस्य मुख्यमन्त्रिणः. अतः मुख्यः मन्त्री, मुख्यः इति विशेषणं, विशेषणपूर्वपदकर्मधारयः. मुख्यः मन्त्री, मुख्यमन्त्री. कार्यालयः, कार्यस्य आलयः, कार्यालयः. षष्ठी तत्पुरुषसमासः. अत्र कश्चित् प्रश्नः. सो मुख्यस्य, मन्त्रिणः, कार्यस्य, आलयः, अर्थः शुद्धः, किन्तु एकस्मिन्नेव युगपत् बहूनां समासः कर्तुं न शक्यते. सो अकार्डिङ्ग् टु द प्रोसेस् आफ् समासस् वी केनाट् कम्बैन् आल् आफ् देम् टुगेदर्.
यद्यपि मुख्यस्य मन्त्रिणः कार्यस्य आलयः इति व्यस्तप्रयोगः शुद्धः बट् यु केन् नाट् गिव् अ सिङ्गल् विग्रहवाक्य एस् मुख्यस्य मन्त्रिणः समासे सर्वदा द्वयोः द्वयोः एव समासः तत्र कः समासः इति प्रदर्शनीयम् इफ् एस् अ विग्रह जस्ट् अण्डर्स्टाण्डिङ्ग् दि मीनिङ्ग् इट् इस् करेक्ट् बट् यु केन् नाट् इण्डिकेट् द समास देर् सो यु हाव् टु टेक् इट् स्टेप् बै स्टेप् अग्रे गच्छामः अग्रिमं पदं प्रिया भगिनी महाराजप्रियसखः महाराजप्रियसखः प्रियसखः प्रियश्च अयं सखा च महाराज महान् च सह राजा च कर्मधारय महाराज्ञः प्रिय सखः महा महा राजन् शब्दः नकारान्तः राजन् इत्यस्य राज्ञः इति भवति यदा समासः भवति तदा महाराजप्रियसखः षष्ठी विभक्तिः किं भवति महाराज इत्यस्य महाराजस्य भवति वा महाराजस्य प्रियसखः राजन् शब्दः तत्पुरुषसमासे अकारान्तः भवति अतः महाराजस्य प्रियसखः सम्यक् सो अत्रापि चत्वारि पदानि सन्ति महाराजप्रियसखः सो बेस्ट् फ्रेण्ड् आफ् द किङ्ग् अतः महाराजस्य प्रियसखः इति षष्ठी तत्पुरुषः तत्र महाराजस्य इत्यत्र समासः अस्ति महान् राजा महान् च असौ राजा च महाराजः विशेषणपूर्वपदकर्मधारयः अत्र राजन् शब्दः अकारान्तः भवति पुनः प्रियसखा प्रियः सखा प्रियसखः अत्रापि कर्मधारयः सखि इति इकारान्तशब्दः समासे अकारान्तः भवति अतः महाराजस्य प्रियसखः सम्यक् अग्रिमं पदमस्ति राहुल् महोदय क्षीरसमुद्रराजतनया चत्वारः पदः वा क्षीरसमुद्रराजतनया इति क्षीरः इव समुद्रः प्रथमम् उपमानपूर्वपदकर्मधारय उपमानं वा अत्र इस् इट् समुद्र लैक् क्षीर वाट् इस् क्षीरसमुद्र ओशन् Kshira is milk. Samudra iti visheshanam va? Kshirasya samudraha. It is an ocean of milk. Oh, evam. Oh, astu shashti tatpurushtarhi. Anantaram samudranam rajan iti? Samudrasya raja va? Kshira samudraha asti. Kshira samudrasya? Kshira samudrasya raja. षष्टि तत्पुरुषः पुनः अनन्तरं क्षीरसमुद्रराजस्य तनया षष्टि तत्पुरुषः तावदेव खलु सम्यक् तावदेव सो क्षीरसमुद्रराजतनया तनया इस् डाटर् डाटर् आफ् हूम् क्षीरसमुद्रराज The king of the milky ocean. Ataha, Kshira Samudra Rajasya Tanaya. Lakshmihi. It is a very famous shloka. Lakshmim Kshira Samudra Raja Tanayam Shriranga Dhameshwarim. So, Kshira Samudra Rajasya Tanaya. Shashthi Tatpurushaha. Kshira Samudra Rajaha. Ityukte kaha. Kshira Samudrasya Raja. Okay. Or, Kshira Samudraha, if you are... See, as I've said, vivaksham ashritya samasaha bhavati. Kshira samudrasya raja, the king of the milky ocean. Iti samanyataha
उच्यते सो क्षीर समुद्र राजः अत्रापि राजन् इति नकारान्तः अकारान्तः भवति क्षीर समुद्रः कः क्षीरस्य समुद्रः क्षीरसमुद्रः षष्ठी तत्पुरुषः वी कैन आल्सो मेक इट एज क्षीर पूरितः समुद्रः क्षीरमयः समुद्रः इति मध्यमपदलोपः अपि वक्तुं शक्यते क्षीरम् एव समुद्रः इट इज नॉट दट मिल्क इटसेल्फ इज अ समुद्र इट इज अ समुद्र विच इज फिल्ड विथ मिल्क और विच इज कंपोज्ड ऑफ मिल्क अतः अवधारणा कर्मधारयः प्रायः न भवेत् मध्यमपदलोपः तु कर्तुं शक्यते अग्रिमः प्रश्नः रामानुजं महोदय नमस्ते I will give a try on this one. I tried, I couldn't get it. No problem. Dhritha Ayuda Yodha Avritaha. I split it as Dhritam Ayudam Yena Saha. That's the first one. And then that is the Samanadhikarna Bahuvrihi. धृतायुधयोद्धः विशेषणपूर्वपदम् आवृत इस् कवर्ड् आर् ओके सो सराउंडेड बाय धृता योद्यः आवृतः येन सह अगेन नो नो आवृतः इज कवर्ड समबडी हु इज सराउंडेड सो आवृतः बाय व्हाट बाय वॉरियर्स बाय वॉरियर्स ओके ओके सो हाउ डू आई डू दैट धृता आयुध आवृतः व्हाट इज द विभक्ति फॉर बाय फॉर व्हिच वन सॉरी By. So surrounded by warriors. Okay. Yodha. Dhritha Yodha. Yodha. Okay. Rame. Yodhena avrtaha. Yena saha? Multiple probably. I mean to surround you. Oh, right. Okay. Yodha. Dhritha Yodha. Yodhabhi. योधैः आवृतः येन सह नो नो येन सह आवृतः स एव आवृतः इज ऑलरेडी समबडी हु इज सराउंडेड ओके ओके सो धृतायुध योधैः आवृतः सराउंडेड बाय वेपन बेरिंग वॉरियर्स इत्यर्थः सो धृतायुध योधैः आवृतः धृतायुध योधावृतः तृतीया तत्पुरुषः Say, Abhimanyu was surrounded by warriors who were all carrying weapons. Okay. Ha, now, Dhritayudha Yodhaihi, warriors who are weapon bearers. Ataha, Dhritayudhaha Yodhaha, Visheshana Purvapada Karmadharayaha, Dhritayudhaha Yodhaha Taihi, Dhritayudha Yodhaihi. What is Dhritayudha? They who are carrying weapons. So, Tatra Bahuvrihi Avashyakaha. Kutra Bahuvrihi, wherever you are saying somebody who has or who is there, we need a Bahuvrihi. Okay. So, Dhritam Ayudham, sorry, there is Ayudha Shabdaha Napumsakalinge Samanyataha. Dhritam Ayudham Yaihi Te Dhritayudhaha. और धृतम आयुधम येन सह धृतायुधः उभयथापि वक्तुं शक्यते समानाधिकरण बहुव्रीहिः ओके थैंक यू सम्यक् उत्तमम् इफ दिस इज अ क्वेश्चन इन एन एग्जाम व्हाट इज द फाइनल आंसर यू हैव टू राइट ऑल
There is no just one answer for it. If it is a multiple samasa, you have to show all the steps of the samasa. So sarvamapi lekhaniyam eva. Yadi paratrayam asti tarhi samasa dvayam pradarshaniyam. Yadi parachatushtayam asti tarhi trayaha samasaha. Practically for COVID exam, you will not get such long ones. You will probably get maximum three words. But if it is a question in an exam also, you have to show all three. The only option you have is you can either start from this, from small and make it big, or you can write this way. That's all. But you still have to show all. Sarvamapi darshaniyam. Is it possible to do dhrita yuta yodhaihi avrataha yaha saha? See, if it is yaha saha, you don't need that bahuvrihi. It is already the avrata himself is the person who is surrounded. So, ya kaha avrataha abhimanyuhu ityukte, avrataha kaha abhimanyuhu eva avrataha. For yaha saha, you don't need a bahuvrihi. Sarvada bahuvrihi samasam smarantu, dvitiyartha tritiyartha, only when you need a different kind of relation, then only we use bahuvrihi. Yaha saha ityasya bahuvrihi na bhavati. Dhritam ayudham yaihi tairavrataha. Then you will just get dhritayudhavrataha. Dhritam ayudham yaihi te dhritayudhaha. Dhritayudhaihi avrataha dhritayudhavrataha. That is a different samasa. Tadapi kartum shakyate. But you won't get the word yodha in that case. What is the prathama vibhakti forms of yodha? Yodhaha yodhav yodhaha. Tatra akarantaha eva. Yodha iti aparam padamasti. Trich pratyayantaha, like karta dharta, tatha rikarantaha yodhri shabdaha asti. Yodha yodharav yodharaha tatra dakara dvayam bhavati. So you will have yodha. Tatra tu rikarantaha. Dhata dhatarav dhataraha iti vat. Yodha yodharav yodharaha iti. Tad bhinnam. Kevalam yodhaha iti tu, yodhaha yodhav yodhaha iti akarantaha bhavati. Agre gachhamaha. Agrimam asti lambodara padambujam. Ramakrishna Rao Mahodaya. Lambodara padambujam. Lambam udaram. Yes, lambam udaram yasya saha lambodaram. Lambodaraha. Lambodaraha. Padma ambujam. Padambujam. Padam. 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 Ambujam. Iva. Pada. Yasya saha. Padambujam. Allah. Allah. Lambodarasya. Padambujam. Correct. Lambodarasya. Padambujam. Padambujam. Ityukte. Ambujam iva padam. Padam ambujam iva. Iva. Padam ambujam iva. Padam eva ambujam. Ubhayam kartum shakyate, depending on the vivaksha. Padam ambujam iva. Or padam eva ambujam. Padam ambujam. Ubhayam api shakyate. Vishesh. Eradu kare. Sama. Thank you, madam. So, lamba, udara, pada, ambujam. Chatvari padani santi. So, final this thing is lambodarasya padambujam. So, the lotus-like feet of Ganesha.
सो लंबोदरस्य पदाम्बुजम् इत्यत्र षष्ठी तत्पुरुषः लंबोदरः लंबम् उदरं यस्य सः लंबोदरः तस्य लंबोदरस्य समानाधिकरण बहुव्रीहिः पदाम्बुजम् सो पदम् एव अम्बुजं पदाम्बुजम् इति अवधारणपूर्वपदकर्मधारयः अपि कर्तुं शक्यते अथवा पदम् अम्बुजम् इव पदाम्बुजम् इति उपमान उत्तरपदकर्मधारयः अपि भवति इट् डिपेण्ड्स् आन् द काण्टेक्स्ट् इन् विच् वी आर् यूसिङ्ग् इट् ओके उत्तमः प्रश्नः अम्बुजम् इत्यत्र कर्तुं शक्यते वा इति सत्यम् अम्बुजम् अम्बुनि जातम् अम्बुजम् इति उपपदसमासः अस्ति उत्तमं सम्यक् थिङ्क् आफ् इट् अम्बुजं कमलम् अम्बु इत्यस्य जलम् इत्यर्थः सो अम्बुनि जातम् अम्बुजम् आर् अम्बुनः जातं बोर्न् फ्रम् वाटर् इट् इस् बेटर् टु से बोर्न् इन् वाटर् यत्तु अम्बुनि जायते तत् अम्बुजम् सो सः अपि समासः अस्ति उपपदसमासः अम्बुनि जातम् अम्बुजम् उत्तमम् अग्रिमं कोऽपि प्रयत्नं करोति वा वीणावरदण्डमण्डितकरा अन्ये केऽपि यैः एतावता प्रयत्नः न कृतः राव महोदय श्रूयते वा हा श्रूयते वीणा वरदण्ड मण्डितकरा वीणा वर दण्डित मण्डितकरा दण्ड मण्डितकरा सम्यक् वीणा वीणा वर वर श्रेष्ठ श्रेष्ठ वीणा वर गोस् वित् दण्ड द ग्रेट् द what the danda is the long portion of the veena mandita I think I'll come from right to left yes please that is easier mandita kara mandita means holding right adorned yes mandita kara it is whose hand is mandita whose hand is mandita adorned adorned that is what is the it is a tatpurusha mandita no bahuvrihi she whose hand is adorned bahuvrihi varadanda I think so we'll take can... this piece whose hand karaha yasyaha karaha veena varadanda manditah okay whose hand is adorned by what we will see next so the first step is veena varadanda manditah karaha yasyaha sa veena varadanda mandita kara Okay. So, kara, the hand is adorned. So, adorned by what? Adorned by Veena. By danda. Adorned by the... Danda of the Veena. Danda of the Veena. So, adorned by danda. Katham uchyate. Tritiya tatpurusha. Samyak. And then vara danda. Long. It is a... No. Tritiya tatpurusha. Vigraha katham bhavati. Vigraha for which one? Vira. Varadanda mandita? Danda mandita. So adorned by danda. Dandena mandita?
सम्यक् वीणा वरदण्डेन मण्डितः वीणा वरदण्ड मण्डितः सो दट् इस् तृतीय तत्पुरुष नेक्स्ट सो वरदण्ड मण्डितः दिस् इस् नो वी हैव नो वीणा वरदण्ड वरः दण्डः वरदण्डः इस् विशेषण कर्मधारय कस्य वरदण्डः कस्य वरदण्ड द ग्रेट् शाफ्ट् आफ् द वीणा ऐ डिडन्ट् गेट् दट् ऐ डिडन्ट् गेट् दट् द दण्ड दण्ड मीन्स् द लाङ्ग् पोर्शन् आफ् द वीणा ओके So how do we say that? Of the veena. Yeah. Varasya. Varasya dandaha. Na. Varaha dandaha is visheshana. The great okay. danda or the shaft. Okay. Of the veena. Okay. So, veenasya. वीणायाः वीणायाः वरदण्डमण्डितः वरदण्डः नौ वी ओन्ली हैव मण्डित वी हैव ऑलरेडी डन सो वीणायाः वरदण्डः वीणायाः वरदण्डः इज षष्ठी तत्पुरुष नौ वरदण्डः इज वरः दण्डः यू ऑलरेडी गेव इट विशेषणपूर्वपद कर्मधारयः वरः दण्डः वरदण्डः किञ्चित् आदौ किञ्चित् क्लेशः बट् इफ् यु गो स्टेप् बै स्टेप् अण्डर्स्टाण्ड् वाट् वि आर् सेयिङ्ग् ओके सो सम्बडि आस्क्स् हियर् केन् वि डु व्यधिकरण बहुव्रीहि वेन् डु वि डु बहुव्रीहि वेन् डु वि डु बहुव्रीहि ऐ मीन् सारि वेन् डु वि डु व्यधिकरण वेन् द टू वर्ड्स् आर् मीनिङ्ग् डिफ्रेण्ट् से वेन् ऐ से Chandraha Maulau Yasya Saha. Chandra is different, head is different. Or Dhanuhu Kare Yasya Saha. Dhanus is different, Kara is different. In this case, it is not, if you just have Veena Kara, then Veena Kare Yasya Hasa or Veena Hasta. Pustaka Hasta. So in that case, we can do Vyadhikarana. Veena Haste Yasya Hasa or Pustakam Haste Yasya Hasa. That is not what we are doing here. Mandita is adorned. What is adorned? The hand is adorned. So both of them are the same. There is no Vayadhikaranya. They are Samanadhikarana because they are both referring to the same object. Ataha Atra Samanadhikarana Bahubrihihi Eva. Okay. So Veena Varadanda Manditaha Karaha Yasyaha Sa. She whose hand is adorned by the Veena Varadanda. Okay. Manditau Karau Yasyaha Sa Ityapi Vaktum Shakyate. You can say she is holding with both hands. Veena Varadanda Manditau Karau Yasyaha Sa Ityapi Vaktum Shakyate. Either way is okay. So Artham Ashritya Tatha Api Vaktum Shakyate. सो अत्र अन्यः प्रश्नः वर दण्ड आर् आल् डिफ्रेण्ट् थिङ्ग्स् इति न इन् दिस् केस् इट् इस् ओन्ली द वरदण्ड आफ् द वीणा इत्येव अर्थः वरः दण्डः इस् नाट् लैक् शी डस् नाट् होल्ड् अ स्टिक् अट्लीस्ट् सरस्वती डस् नाट् होल्ड् अ स्टिक् इन् हर् हेण्ड् इट् इस् द शाफ्ट् आफ् द वीणा वीणायाः वरदण्डेन मण्डितः करः यस्याः सा Veenacha Varadandascha. There is no Varadanda. What is Varadanda? There can be Varada Hasta. Okay. So there can be a hand in which he is holding a Varada Mudra. But Varadanda is not, I mean, there is no stick or a wand. I mean, it may be holds good for a fairy,
they have that, you know, the wand stick. So in that case, maybe that will work. But Sarasvatyaha haste varadandaha na bhavati. Kim bhavati veenayaha shreshtaha dandaha. Varaha dandaha ityukte. Shreshtaha dandaha ityarthaha. Varaha iti veenayaha visheshanam bhavati chet varaveena iti bhavati. Tatra Karnataka Sangite prasiddham ekam geetam asti. Varaveena mridupani ityadi. Tatra tu varaveena varaveena iti bhavati. Ayam shlokaha atyantam prasiddhaha. Ya kundendu tushara haradhavala, ya shubhra vastranvita, ya veena varadanda manditakara, ya shveta padmasana ityadi. Varaha ityukte shreshtaha ityarthaha, the excellent, best ityarthaha. Agre gacchamaha. Atra kinchit yatha yatha adhikaha ityukte samasaha dirghaha bhavati tatra kleshaha bhavati. Please don't get disappointed or downhearted by it. So asmin stare vastutaha parikshayam tu samanyataha dvayohu padayohu bahuna trayanam va prichanti etadrishaha dirgha samasan saha parikshayam na bhavanti kintu jnatavyam bhavatyeva yadi samskrita kavye kutrapi yatkimapi kavyam patitum icchanti tatra jnatavyam tatra artham ashritya vigraha vakyasya kathanam abhyasaniyam. Okay, so this is purely for practice. Don't worry if you are not able to get it right the first time or even the second time. Abhyasena nischayena siddhyatyeva. Okay, so janana marana dukkha cheda dakshaha chaitanya mahodaya vipashchit. Jananam marana jananam cha maranam cha dukkham cha janana marana dukkha dukkhani janana marana dukkhani janana marana dukkhanam cheda janana marana dukkha cheda shashti tatpurusha samyak janana marana dukkha chede daksha saptami tatpurusha janana marana dukkha cheda daksha samyak uttamam. So atra janana marana dukkha cheda daksha pancha padani santi. So janana marana dukkha chede dakshaha dakshaha samarthaha praveenaha ityadi saptami tatpurushe bhavati. Tatra janana marana dukkha chede dakshaha. So cutting, so he who is expert in destroying janana marana dukkha. So tatra janana marana dukkhasya chedaha janana marana dukkha chedaha ityatra shashti tatpurushaha. Idanim janana marana dukkha ityatra yatha mahodayena uktam jananam cha maranam cha dukkham cha iti vigraha uchyate chet janana marana dukkhani itare tara dvandvaha janana marana dukkhanam chedaha, that is a valid vigraha. What I have done here is janana marana yohu dukkham, the difficulty or the sorrows of janana and marana. Janana marana dukkham tasya chedaha iti maya vigraha dattaha kintu tatha api vigraha datum shakyate. Both are correct. I mean, it can be janana marana and dukkha tesham chedaha iti vyakhyane drashtavyam katham vadanti iti. But grammatically, both are correct. You can say jananam cha maranam cha dukkham cha janana marana dukkhani tesham chedaha ityapi vaktum shakyate. Jananam cha maranam cha janana marane iti itaretara dvandvaha tayohu dukkham janana marana dukkham tasya chedaha ityapi vaktum shakyate. Both of them are correct, as in there is no harm to meaning with both of it. Okay, ataha ubhayam ubhayathapi vaktum shakyate. Etadapi dakshinamurtehe shlokah asti janana marana dukkha cheda daksham namami. Okay, samyak. Oh, samaptam atra dirgha samasaha drishtaha agrimaha abhyasaha asit
एकः एकमेव पदं समासद्वयम् अर्थम् आश्रित्य द्वेधा विग्रहवाक्यं वक्तव्यम्. सुजाता भगिनि, रामः दीर्घबाहुः आसीत्. रामः दीर्घबाहुः आसीत्. दीर्घौ बाहु यस्य सः दीर्घबाहुः. बहुभिः व्याधः दीर्घबाहुना पक्षीशावकं गृहीतवान्. दीर्घः बाहुः तेन तृतीय तत्पुरुषः. न न, दीर्घः बाहुः कः समासः? दीर्घः बाहुः कर्मधारयः. कर्मधारयः, उत्तमम्. सो रामः दीर्घबाहुः इत्यत्र दीर्घः बाहुः यस्य सः, अथवा बेटर् इस् दीर्घौ बाहुः यस्य सः. बोत् आर्म्स् आर् लाङ्ग्. दीर्घौ बाहू यस्य सः दीर्घबाहुः इति बहुव्रीहिः. व्याधः दीर्घबाहुना इत्यत्र दीर्घः बाहुः वित् अ लाङ्ग् आर्म्. तत्र अन्यपदार्थस्य प्राधान्यं नास्ति. दीर्घः बाहुः दीर्घबाहुः तेन इति कर्मधारयसमासः. उत्तमम्. अग्रिमं, विशालगृहे दश कर्मकराः कार्यं कुर्वन्ति. विशालगृहः धनिकः सुखेन जीवति. सुधा भगिनि, द फर्स्ट् वन् इस् विशालः, विशालं गृहं तस्मिन्, दट् इस् कर्मधारय. एण्ड् द सेकेण्ड् इस् विशालगृहः यस्य सः बहुव्रीहि. फॉर विशालगृह धनिकः. विशाल, अगेन प्लीज, सॉरी. द फर्स्ट वन इज, फर्स्ट वन इज ओके. सेकंड वन, विशालं गृहः, गृहं यस्य सः, विशालं गृहं यस्य सः. उत्तमम्. सो विशालं गृहं, विशालगृहं तस्मिन्, सो इन् द बिग् हौस् इत्यर्थः. तत्र गृहस्य एव प्राधान्यम्. विशालगृहः धनिकः इत्यत्र तु विशालं गृहं यस्य सः विशालगृहः. ही हू हेज् अ बिग् हौस् इत्यर्थः. विशालगृहः, उत्तमम्. अग्रिमं, महादेवन् महोदय, बालाः श्वेतवस्त्रं धृत्वा क्रीडन्ति. श्वेतं वस्त्रं, श्वेतवस्त्रं कर्मधारय. श्वेतवस्त्राः बालाः क्रीडन्ति. श्वेताः वस्त्राः येषां ते, श्वेतानि वस्त्राणि, श्वेतानि वस्त्राणि येषां ते, श्वेतवस्त्राः. बहुव्रीहिः, सम्यक्. सो श्वेतवस्त्रं धृत्वा, सो श्वेतं वस्त्रं, श्वेतवस्त्रं तद्धृत्वा इति कर्मधारयः. श्वेतं वस्त्रं येषां ते, श्वेतवस्त्राः, अथवा श्वेतानि वस्त्राणि येषां ते. बहुव्रीहि समासः. उत्तमम्. अग्रिमम्, पद्मनाभन् महोदय. नमस्ते, श्रूयते? श्रूयते. गणेशप्रसादेन अविघ्नं भवतु कार्यक्रमः. अविघ्नः सम्पन्नः. अविघ्नं न विघ्नम् अविघ्नं नञ् तत्पुरुष विघ्नः भवेत्. अविघ्नः, इट् इस् नाट् तत्पुरुष. कार्यक्रमे अविघ्नं भवतु. लेट् देर् बि अब्सेन्स् आफ् विघ्नस्.
अब्सेन्स् इत्यस्य प्राधान्यम् अभावः ओके विघ्नस्य अभावः अविघ्नम् अविघ्नः अविघ्नम् इत्येव अव्ययी भावः ओके कार्यक्रमः अविघ्नः सम्पन्नः अविघ्नः अभावः दिस् इस् बहुव्रीहि कार्यक्रमः अविघ्नः ओके अविद्यमानं विघ्नं यस्य सः अविघ्नः न विद्यन्ते विघ्नाः यस्य सः अथवा यस्मिन् सः बहुव्रीहि समासः सम्यक् अन्तिमम् अन्ये केऽपि वक्तुम् इच्छन्ति जयश्री भगिनी नमस्ते भगिनि प्रथमं महाबलः भीमः वृक्षम् उत्पाटितवान् महान् बलं यस्य सः महत् बलं यस्य सः अग्रे सः तपसा महाबलम् अर्जितवान् महान् बलं विशेषणपूर्वपदं महत् बलम् बलशब्दः नपुंसकः अतः सो महत् बलं यस्य सः महाबलः भीमः इत्यत्र बहुव्रीहिः महत् बलं महाबलम् इत्यत्र कर्मधारयः उत्तमम् अत्र अभ्यासः समाप्तः पुनः पुनः आवृत्तिं कुर्वन्तु निश्चयेन समासः सुलभतरः भवति यु विल् फैंड इट् इट् बिकम्स् मच् ईजियर् वित् टैम् एस्पेशलि एस् यु कीप् रिपीटिङ्ग् द पेटर्न्स् सो अत्र समासस्य विषयः समाप्तः तद्धितानां विषये किञ्चिदद्य परिचयमात्रं कारयामि अग्रिमवर्गात् विस्तरेण अध्ययनं कुर्मः तद्धिताः किं नाम तद्धितम् इति तद्धितः इत्यस्य कः अर्थः इति चेत् संस्कृते पदं द्विविधं भवति द्विविधानि पदानि अस्माभिः उपयुज्यन्ते तिङन्तं सुबन्तम् इति तिङन्तम् अथवा क्रियापदम् इत्यपि वदामः पठति अपठत् पठेत् पठतु इत्यादि सर्वमपि तिङन्तं भवति तत्र धातुः भवति धातोः तिङ् इति प्रत्ययाः भवन्ति यत्र कुत्रापि सामान्यतः वयं पदम् इति वदामः पदे भागद्वयं भवति प्रकृतिः प्रत्ययः सो मोस्ट् आफ् द संस्कृत वर्ड्स् आर् क्रियेटेड् बै जायिनिङ्ग् अ प्रकृति वित् अ प्रत्यय प्रत्यय इस् अ सफिक्स् प्रकृति इस् अ रूट् तिङन्तेषु धातुः प्रकृतिः भवति पठ धातुः वन्द धातुः इत्यादि वदामः पठ धातोः तिङ् इति प्रत्ययाः भवन्ति So, ting is a technical term of vyakarana. There are 18 pratyayas. Tiptaschi iti vadamaha. Yat pathati, pathataha, anti ityadi shruyate, te pratyayaha. So, dhatoho ting pratyayanam yojanena tingantam bhavati. So, tingante vayam jani maha ekasya eva dhatoho bhinneshu lakareshu, bhinneshu purusheshu, bhinneshu vachaneshu, भिन्नं भिन्नं रूपं भवति पठधातुः अस्ति तत्र लट्लकारः चेत् पठति पठतः पठन्ति इति प्रथमपुरुषे इत्यादि भवति एवं सुबन्तम् अथवा नामपदम् इति वदामः तत्र प्रातिपदिकात् सुप् इति प्रत्ययाः भवन्ति सो वी हाव् समथिङ्ग् कॉल्ड् अ प्रातिपदिक आर् द नामिनल् रूट् वयं शब्देषु अकारान्तः पुल्लिङ्गः रामशब्दः आकारान्तः स्त्रीलिङ्गः सीताशब्दः नकारान्तः पुल्लिङ्गः गुणिन् शब्दः इति वदामः तत्र राम सीता गुणिन् इत्यादीनां
प्रातिपदिकम् इति नाम भवति. प्रातिपदिकात् सुप् इति प्रत्ययाः भवन्ति. सो सुप् इति पुनः व्याकरणस्य संज्ञा अस्ति. सो देर् आर् 21 सफिक्सस् विच् वि कलेक्टिव्लि काल् एस् सुप्. सो वाट् एवर् यु हियर् इन् रामः रामौ द औ रामाः एट्सेट्रा दे आर् आल् द सफिक्सस्. सो एकस्य प्रातिपदिकस्य भिन्नासु विभक्तिषु भिन्नेषु वचनेषु रूपं भवति. कदाचित् भिन्ने लिङ्गे यथा तद् इति प्रातिपदिकम् अस्ति, पुल्लिङ्गे भिन्नं रूपं, स्त्रीलिङ्गे भिन्नम् इत्यादि विभक्तिं वचनं लिङ्गम् आश्रित्य रूपभेदः भवति. देर् आर् ओन्ली टू कैण्ड्स्. एनी वर्ड् विच् वि यूस् इन् संस्कृत हेस् टु बि ईदर् सुबन्त आर् तिङन्त, अन्यत् नास्ति. अव्ययम् इति तु अस्ति, तत्तु सत्यं. यत्र रूपभेदः न भवति, विच् डस् नाट् चेञ्ज् इट्स् फार्म्स् ईदर् अकार्डिङ्ग् टु विभक्तिवचन लिङ्ग वाट् एवर्, बट् टेक्निकलि अव्ययस् आर् आल्सो कन्सिडर्ड् एस् सुबन्तस्. व्याकरणदृष्ट्या सुबन्तेषु एव अव्ययानाम् अपि अन्तर्भावः भवति. अतः सुबन्तं तिङन्तम् इति पदद्वयमेव भवति संस्कृते. इदानीं धातुः इत्यस्ति, प्रातिपदिकम् इत्यस्ति. धातुः कथं भवति, प्रातिपदिकं कथं भवति इति पुनः अग्रे द्रष्टुं शक्यते. सो वेन् यु हाव् से रामः, ऐ केन् से ओके राम प्लस् सु प्रत्ययः. इदानीं राम इत्यस्ति, तत्र पुनः विभागः कर्तुं शक्यते वा? केन् ऐ स्प्लिट् इट् फर्दर्? So some pratipadikas can be split, some cannot. So pratipadikam, pratipadikam iti nominal root iti kathayamaha. Shabda rupanam moolam yat rupam prakritihi bhavati tat pratipadikam. Pratipadikasya nirmanam katham bhavati iti pashyamaha chet. Pratipadikam chaturdha bhavati. Kridantani pratipadikani, तद्धितान्तानि प्रातिपदिकानि, समासरूपाणि, अव्युत्पन्नानि इति चतुर्धा प्रातिपदिकं भवति. देर् आर् फोर् कैण्ड्स् आफ् प्रातिपदिकस्. कृदन्ताः, पूर्वत्र एव परिचये शिक्षावर्गे च बहवः कृदन्ताः अधीताः. धातोः कृत् प्रत्ययस्य योजनेन प्रातिपदिकं भवति. पठितवान्, पठित्वा, प्रपठ्य, पठितुं, पठिता, पठनम् इत्येवं धातोः कृत् प्रत्ययस्य योजनेन प्रातिपदिकं भवति. सो तेषां कृदन्ताः इति नाम. एवमेव सुबन्तेभ्यः तद्धितप्रत्ययानां योजनेन तद्धितान्तं प्रातिपदिकं भवति. यु केन् आल्सो डिरैव् प्रातिपदिकस् फ्रम् अदर् nouns by adding taddhita pratyayas. Dasharathihi, buddhiman, janata ityadi taddhitanta pratipadikani bhavanti. Samasaha adhuna eva asmabhihi adhitaha dvayoho subantayoho melanena punaha pratipadikam bhavati. Sita pati, sitayaha patihi dvayoho melanena sita pati iti pratipadikam bhavati. तस्य सर्वासु विभक्तिषु रूपाणि भवन्ति. सो मोस्ट् आफ् द प्रातिपदिकस् इन् संस्कृत आर् डिरैव्ड्, दट् इस् यु केन् ईदर् डिरैव् देम् फ्रम् अ धातु बै आडिङ्ग् कृत् प्रत्ययस्, फ्रम् अदर् नौन्स् बै आडिङ्ग् तद्धित प्रत्ययस्, आर् बै कम्बैनिङ्ग् टु नौन्स्. ओके, बट् देर् आर् आल्सो अ फ्यू words which are called avyutpanna. Avyutpanna means underived, where you cannot split it further. Dittaha, davittaha ityadi namani, they are some names where there is no split. Gauhu, manihi ityadi api shabdaha santi, where you cannot split it further, we call it as avyutpanna. But compared to the number of words in Sanskrita, the vyutpanna derived pratipadikas are much more. That is why the vocabulary of Sanskrita is basically infinite. Why? Because you can keep on creating newer and newer words by samasas or taddhitas or kridantas.
सो एवं प्रातिपदिके तद्धितान्तः इति भवति. तर्हि तद्धितः नाम कः इति चेत् सुबन्तेभ्यः अर्थविशेषे योज्यमानाः प्रत्ययाः तद्धिताः. तद्धितस् आर् सफिक्सस् विच् आर् एडेड् टु नौन्स् इन् स्पेसिफिक् मीनिङ्ग्स् विशिष्टम् अर्थं बोधयितुं नामपदेभ्यः सुबन्तेभ्यः ये प्रत्ययाः योज्यन्ते ते तद्धितप्रत्ययाः. उदाहरणं पश्यामः, दशरथ इति अस्ति, दशरथः. सो तस्य पुत्रः इत्यर्थे दाशरथिः इति भवति. दशरथस्य इदं राज्यं, द किङ्ग्डम् आफ् दशरथ, समथिङ्ग् दट् बिलाङ्ग्स् टु दशरथ इस् काल्ड् दाशरथम्. दशरथस्य भावः दशरथत्वं. सो एकस्मात् एव सुबन्तात् अर्थविशेषे टु डिनोट् डिफरेण्ट् मीनिङ्ग्स् वि आड् डिफरेण्ट् प्रत्ययस्. दे आर् काल्ड् तद्धितप्रत्ययस्. सो बहवः अर्थाः सन्ति. जनानां समूहः जनता, व्याकरणम् अधीते वैयाकरणः, नावा तरति, हि हू क्रासेस् वित् अ शिप् इस् नाविकः इत्येवं बहुविधाः अर्थाः. सो टु एड् आन् डिफरेण्ट् मीनिङ्ग्स् टु नौन्स् वि यूस् सफिक्सस् विच् आर् काल्ड् तद्धितप्रत्ययाः. सो वस्तुतः तद्धितः इत्युक्ते प्रत्ययः. तद्धित इस् अ सफिक्स्, वेरस् तत्र अण्, थन्, तल्, इञ् इत्यादि प्रत्ययाः सन्ति. तद्धितान्त, दट् विच् एण्ड्स् वित् अ तद्धितान्त ईस् अ प्रातिपदिक. द नौन् फार्म् वि गेट् बै आडिङ्ग् अ तद्धितप्रत्यय इस् काल्ड् तद्धितान्त. यथा वैयाकरण इत्यत्र अण् इति प्रत्ययः अस्ति अन्ते, नाविक इत्यत्र ठन् इति प्रत्ययः अस्ति, जनता इत्यत्र जन ता, ता इत्युक्ते तल् इति प्रत्ययः, दाशरथि, द इ देर् इस् फ्रम् द इ प्रत्यय. सो दीस् वर्ड्स् आर् काल्ड् तद्धितान्तस्. सो तद्धितः इत्युक्ते प्रत्ययः, तद्धितान्तः शब्दः, तद्धितान्तं प्रातिपदिकं भवति. सो फार् आल् तद्धितान्तस् यु विल् हाव् फार्म्स् लैक् रामः, रामौ, रामाः. यु केन् से वैयाकरणः, वैयाकरणौ, वैयाकरणाः, नाविकः, नाविकौ, नाविकाः इत्यादि भवति. तद्धितार्थः इति भवति तद्धितप्रत्ययेन बोध्यः अर्थः. What is the meaning that is being conveyed by the taddhita pratyaya? Say, vyakarana is grammar. When you add an to make it vyakarana, what is the meaning that it is giving? He who studies vyakarana. So, adhite, vyakaranam adhite vyakaranah. So, now is a ship. Navika, when you say navika, he who crosses with a ship is navika. So tarati ityarthah taddhita pratyayena bodhyate. Janata, jana is people. Tal iti pratyayena samuhah, a group of people. So dasharathi, dasharathasya apatyam, apatyam child ityarthah, putrah va putri va apatyam. सो एते विशिष्ट अर्थाः तद्धितार्थाः, तद्धितप्रत्ययानाम् अर्थाः. सो वि गेट् आल् दीस् मीनिङ्ग्स् बिकास् आफ् दीस् सफिक्सस्. सो तद्धितप्रत्ययः भवति, तस्य प्रत्ययस्य विशिष्टः अर्थः भवति, तस्य प्रत्ययस्य योजनेन नूतनः शब्दः भवति. वि आर् डिरैविङ्ग् न्यू वर्ड्स् फ्रम् नौन्स् बै आडिङ्ग् तद्धित प्रत्ययस्. अस्मिन् स्तरे किं ज्ञातव्यम् इति चेत्, सो प्रत्ययः न ज्ञातव्यः. वि डोण्ट् हाव् टु गो इन् टु द लेवल् आफ् प्रत्ययस् इन् दिस् कोर्स्. कः प्रत्ययः इति न ज्ञातव्यम्. किं ज्ञातव्यं? शब्दः कः अर्थः. सो तद्धितान्तशब्दाः तेषां विग्रहः,
विग्रहः इति समासेषु अपि ज्ञातवन्तः. किम्? अर्थबोधनार्थं, टु अण्डर्स्टाण्ड् द मीनिङ्ग् आफ् अ समास वि हाव् विग्रह. सिमिलर्लि फार् अण्डर्स्टाण्डिङ्ग् द मीनिङ्ग् आफ् अ तद्धित शब्द आल्सो वि केन् हाव् विग्रह. सो विग्रह इस् नाट् लिमिटेड् टु समासस्, तद्धितस्यापि अर्थबोधार्थं विग्रहः भवति. अत्र तु शब्दः विग्रहः तावदेव अपेक्ष्यते. यथा दाशरथिः इत्युक्ते दशरथस्य पुत्रः. धनवान्, धनम् अस्य अस्ति. हि हू हेज़् मनी इस् धनवान्. जनता, जनानां समूहः इत्यर्थः. प्रत्ययज्ञानं न अपेक्षितं. रूपसिद्धिनियमाः, हौ डु यु गेट् दाशरथि फ्रम् दशरथ, हौ डु यु गेट् धनवान् फ्रम् धन अण्ड् मतुप्, you have matu pratyaya, all that you don't have to worry at this stage. Agre yada taddhita pratyayana madhyayanam kriyate tada gnyayate. Idanim tu kevalam pramukhanam taddhitanta shabdanam tesham arthasya vigraha vakya rupena arthasya cha gnyanam apekshyate. Tat vayam pathamaha tatra सप्त प्रभेदाः सन्ति. अपत्यार्थकाः अर्थात् पुत्रः पुत्री इत्यर्थे तद्धितप्रत्ययाः, के तद्धितान्तशब्दाः. देर् आर् डिफ्रेण्ट्, यु हव् टु रिमेम्बर् फार् ईच् मीनिङ्ग् देर् आर् सेवरल् डिफ्रेण्ट् तद्धितप्रत्ययस्, सो यु विल् गेट् डिफ्रेण्ट् कैण्ड्स् आफ् फार्म्स्. इफ् यु से दशरथस्य पुत्रः, इट् विल् बि दाशरथी. बट् इफ् यु से वसुदेवस्य पुत्रः, इट् विल् बि वासुदेव. If you say Pandoho putraha, it will be Pandava, and so on. Vinatayaha putraha Vainateyaha. So in the same meaning, you will have different kinds of taddhitantas. So apatyarthakaha taddhitaha drishyante, bhavarthakaha, the quality or the attribute of something. Say sweetness is madhurata. Whereas valor or bravery, shurasya bhavaha shauryam ityadi bhavanti. Tasya idam, something which belongs to somebody. So indrasya ayam aindraha, mama ayam madiyaha. So tasmin arthe kechana shabdaha bhavanti. Matvarthiyaha iti uchyante. So dhanam asya asti dhanavan, gunaha asya asti guni, etadrishaha shabdaha. Tarap tamap, comparative and superlative, right? So sundara taraha chatura tamaha ityadi. Avyayani yatha kridantani avyayani santi ktva lyap tumun ityadi evam taddhitantani avyayani santi tani pashyamaha. Vishesha arthaha, there are some very special kinds of taddhita words, very popular words which are taddhitantas, tesham artham api janimaha. So this is what we are going to study in the next probably 2 or 3 classes. There is not much detail that you need here. Just understand what are the words and what is the vigraha. Atra adhyavayam taddhitanam samanya parichayam praptavantaha. Taddhitaha ityukte subantebhyaha namapadebhyaha arthavisheshe yojyamanaha pratyayaha. So taddhitas are pratyayas which are added to nouns in specific meanings. So we are generating new words using taddhita pratyayas. So bahushu artheshu bahavaha taddhita pratyayaha santi. Actually, if you look at grammar, there are more than 250 taddhita pratyayas. They are the widest range of pratyayas in vyakarana. Prasiddheshu artheshu प्रसिद्धाः तद्धितान्तशब्दाः, तेषां विग्रहवाक्यं च ज्ञातुं वयम् अग्रे प्रयत्नं कुर्मः. श्वः रघुवंशस्य अध्ययनम् अनुवर्त्यते. मङ्गलं करोमि. प्रश्नाः सन्ति चेत् पृच्छन्तु. गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे. न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो.
So please raise your hands if you have any questions. Prashnaha santi chet hastam unnayantu. Jai Shri Bhagini. No Bhagini. By mistake. Yeah. No problem. Anekepi prashnaha. No? Astu. Tarhi, shvaha milamaha. Dhanyavadaha.